नमस्ते प्रिय प्रेक्षकाः सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। भारतराष्ट्रे आधिकारिकविपणने बृहती वर्धना एव रेखाङ्किता अस्ति। 25-द्विसहस्रतमे वर्षे राष्ट्रस्य आधिकारिकविपणनमूल्यम् आहत्य 6.11 लक्षं कोटि रूप्यकाणि आसन् इति तज्ञाः वदन्ति। अतीतवर्षे 1% एव अस्यां मेखलायाम् आसन् इति पठनानि सूचयन्ति। 30-द्विसहस्रतमवर्षे सम्पत्स्यमाने सति ओन्लैन् विपणिः 18,000 कोटि $US तले आगमिष्यति। द्रुतव्यापारकर्मणि राष्ट्रम् आगोलनेतृत्वे अग्रे एव वर्तते। अतीत 5 वर्षाभ्यन्तरे राष्ट्रस्य ओन्लैन् शॉपिङ्ग् मेखला अभिवृद्धिः द्विगुणी भविष्यति। यूनां समूहः एव महत् प्राधान्यम् ओन्लैन् व्यापारे कल्पयन्ति। प्रधानमन्त्री श्री नरेन्द्रमोदी महोदयस्य वधार्थं पद्धतिम् आविष्कृतान् 3 भीकरान् बिहार राज्ये रक्षपुरुषसङ्घः न्यग्रहीत्। एतदर्थं ते भीकराः अमेरिका राष्ट्रस्य चारसङ्घं CIA सङ्घं प्रति व्यवहारं कृतवन्तः इति ज्ञायते। यदि 22 दिनाभ्यन्तरे श्री नरेन्द्रमोदी महोदयं हनिष्यति तर्हि पारितोषिकं दातव्यमिति ते चोदयन्ति स्म। 22-द्विसहस्रतमे वर्षे कोल्कत्ता विमानपत्तनस्थानं विनाशयितुं ते पद्धतिम् आविष्कृताः आसन्। तेषां सकाशात् लैपटॉप इलेक्ट्रॉनिक्स् सुविधाः च निगृहीताः। संघस्य प्रधानी अमन तिवारी बिहार राज्य बक्सर देशीयः भवति। धन्यवादः।